सर्वलोकेश्वरे नमः। ॐ सर्वकर्मफलप्रदाय नमः। ॐ सर्वतीर्थमये नमः। ॐ पुण्याय नमः। ॐ देवयोनिये नमः। ॐ अयोनियाय नमः। ॐ भूमियाय नमः। ॐ निर्जनाय नमः। ॐ आहाय नमः। ॐ निर्जनाय नमः। ॐ निराकाराय नमः। ॐ सर्वकर्ममधिन्ये नमः। ॐ सर्वलोकप्रियाय नमः। ॐ वाण्याय नमः। ॐ सर्वविद्यादिदेवताय नमः। ॐ पार्वत्ये नमः। ॐ देवमात्रे नमः। ॐ महिष्ये नमः। ॐ विद्यामालिन्ये नमः। ॐ तेजोवत्ये नमः। ॐ महामात्रे नमः। ॐ कोटिसूर्यसमप्रभाय नमः। ॐ देवताय नमः। ॐ वह्निरूपाय नमः। ॐ तेजसे नमः। ॐ वह्निरूपिण्ये नमः। ॐ गुणाश्रयाय नमः। ॐ गुणमध्याय नमः। ॐ गुणत्रयविवर्जिताय नमः। ॐ कर्मज्ञानप्रदाय नमः। ॐ शान्ताय नमः। ॐ सर्वसंहारिकारिणे नमः। ॐ ब्रह्मज्ञानाय नमः। ॐ धर्मनिष्ठाय नमः। ॐ सर्वधर्मविवर्जिताय नमः। ॐ नमः। ॐ भारतीय नमः। ॐ ब्राह्मण्ये नमः। ॐ कल्पाय नमः। ॐ कराये नमः। ॐ पुलिङ्गपिञ्जराय नमः। ॐ ब्राह्म्ये नमः। ॐ नारायण्ये नमः। सूक्ष्माय नमः। ॐ मातुराय नमः। ॐ नीलसङ्गासी ॐ नीरालासाय नमः। ॐ निमग्नाय नमः। ॐ नीलसङ्गाय नमः। ॐ विद्याय नमः। ॐ नन्दिन्ये नमः।